ॐ श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 46 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे आदौ तावत् वयं यजधातोः अवशिष्टानि रूपाणि लिङ्गादिषु यानि रूपाणि आसन् तानि यजेत यजेयत इत्यादीनि उक्तवन्तः। ततः तत्र इज्यात् यक्षीष्ट अयाक्षीत अयष्ट इत्यादिषु रूपेषु अपि व्याख्यागतं विशेषं दृष्ट्वा वयं यजधातोः रूपाणि पठितवन्तः। ततः अस्माभिः डुवप बीजसन्ताने इति धातुः पठितः। बीजसन्तानं क्षेत्रे विकीर्णं गर्भाधानं च भवति इति अर्थः विशेषेण दृष्टः। छेदनार्थे अपि अयं धातुः भवति इति ग्रन्थकारेण उक्तम्। केशान् वपति उवाप ऊपे वप्ता उप्यात् वप्सीष्ट अवाप्सीत अवप्सता इत्यादीनि अन्यानि अपि रूपाणि अस्य दृष्टानि। ततः वह प्रापणे इति धातुः पठितः। तस्य उवाह उवहित इत्यादीनि रूपाणि दृष्टानि। वोढ ऊहे वोढ वक्ष्यति वक्ष्यते अवाक्षीत् अवोढामवाक्षुः इत्यादीनि रूपाणि अपि तस्य दृष्टानि। अवोढ आत्मनेपदपक्षे अवोढ अवक्षादामवक्षता अवोढः अवोढम् इत्यादीनि रूपाणि अपि दृष्टानि। ततः वस निवासे इति धातुः पठितः। अत्र वसति उवास इति रूपाणि दृष्ट्वा ततः शासिवसिकसीनाञ्च इति सूत्रं पठितम्। इणुकोभ्यां परस्य येषां सस्य शः स्यात् इति सूत्रस्य अर्थः दृष्टः। ऊषतुः ऊषुः उवसिथ उवस्थ वस्ता इत्यादीनि रूपाणि दृष्टानि। लृट्लकारे तु सस्यार्धधातुकिति पठितं सूत्रं ग्रन्थकारेण स्मारितं। वत्स्यति इति उदाहरणं पठितं। ततः उष्यात् अवात्सीत् अवात्ताम् इति अन्यानि अपि उदाहरणानि दृष्टानि। वेयः तन्तुसन्ताने इति अग्रिमः धातुः पठितः। वयति वयते इत्यादीनि रूपाणि भवन्ति। अन्येपि विशेषाः एतद्धातुसम्बद्धाः बहवः पठिताः। तत्र वेयो वैः इति धातुः आदौ दृष्टः। वेयधातोः स्थाने वै इति आदेशः विकल्पेन भवति। लिटि परतः इकारः उच्चारणार्थः भवति। उवाय इति रूपं दृष्टं। तत्र ग्रहिज्या वै व्यधि वष्टि विचति वृश्चति पृच्छति वृच्छतीनाङ् इति च इति सूत्रं पठितम्। येषां किति च सम्प्रसारणं स्यात् इति इकारस्य सम्प्रसारणे प्राप्ते तत्र सम्प्रसारणस्य निषेधः उक्तः। लिटिवयो यः वयो यस्य सम्प्रसारणं न स्यात् लिटि इति अर्थः दृष्टः। ऊयतुः ऊयुः इति उदाहरणानि साधितानि। तत्रैव वश्चास्यन्यतरस्याङ्किति इति वयः यस्य विकल्पेन वकारादेशः किति लिटि भवति इति अर्थः दृष्टः। ऊवतुः ऊवुः ऊवयिथ इत्यादीनि उदाहरणानि च तत्र दृष्टानि। ततः वयेस्तासौ अभावात् थलिनित्यमिति इति अर्थः दृष्टः। स्थानिवद्भावेन ङित्वात् तङ् भवति इति पठितम्। ऊये ऊवे इति उदाहरणे अपि दृष्टे। ततः वयादेशाभावे तु विशेषः वेयः इति सूत्रेण पठितः। वेयो न सम्प्रसारणं स्यात् इति। अतः ववौ ववतुः ववुः वविध ववाथ ववे ववाते वेविरे एवं ववे ववाते वेविरे इत्यादीनि अन्यानि अपि रूपाणि दृष्टानि। ततः वाता ऊयात् वासिष्टा अवासीत् इत्यादीनि रूपाणि अन्यानि सर्वाणि अपि दृष्टानि। ततः सप्तोत्तरशततमः धातुः ञे इति पठितः संवरणार्थे। तस्य व्ययति व्ययते इति उदाहरणद्वयं पठितं। ततः नव्योलिटि इति तत्र सूत्रं पठितं। ज्ञेयः आत्मन् न स्यात् लिटि इति अर्थः दृष्टः। ततः वृद्धौ
वृद्धौ सति तत्र तदेव अग्रे रूपं विव्याय इति साधितं, परन्तु अत्र सिद्धान्तः अपि कश्चन पठितः यत् परमपि हलादिशेषं बाधित्वा यस्य सम्प्रसारणं भवति, नाम यकारस्य सम्प्रसारणं भवति उभयेषां ग्रहणसामर्थ्यात्, अन्यथा वच्यादीनां ग्रह्यादीनां च अनुवृत्त्यैव सिद्धे किं तेन, नाम उभयेषाम् इत्यस्य ग्रहणेन किं। ततः विव्याय विव्यतुः विव्युः इत्यादीनि रूपाणि साधितानि। थलिपरतः तु नित्यमिड् भवति, इडत्यर्दिव्य इति नाम इत्यनेन, अतः विव्यीध इति एव रूपं। ततः विव्याय विव्यय विव्ये व्याता वीयात व्यासिष्ट अव्यासीत् अव्यास्त इत्यादीनि अन्यानि अपि रूपाणि साधितानि। ततः व्ये धातोः नामसङ्कीर्तनमात्र पुरस्सरम् आरम्भमात्रं केवलं गतपाठे अस्माभिः कृतम्। अयं धातुः स्पर्धार्थे भवति, किञ्च शब्दार्थे अपि भवति इति तत्र अस्माभिः पठितं मूले व्याख्यायां च। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। वीयादिति कित्वात् वचिस्वभियजादीनां किदिति सम्प्रसारणे पूर्वरूपे अकृतसार्वधातुकयोर्दीर्घः इति दीर्घः वीयास्तां व्यासीष्टेति आशीर्लिङि सीयुडि आत्वम् अव्यासीदिति लुङि सिचि आत्वे इट्सकोः सिजिलोपः अव्यासिष्टाम् इत्यादि अव्यास्तेति लुङि आत्मनेपदे अव्येसत इति स्थिते आत्वमिति भावः अव्यासाताम् इत्यादि अव्यास्यत् अव्यास्यत इति ह्वि धातुरनिट् ञत्वाद् उभयपदी शब्दे चेति आकारणार्थ आगच्छ इत्यादि शब्दोऽत्र विवक्षितः इति एतावान् विशेषः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे 46-तमः पाठः गतपाठः भ्वादिप्रकरणस्य आसीत्। अधुना तावत् भ्वादिप्रकरणस्यास्य अस्माकं क्रमे 47-तमः पाठः आरब्धो भवति। सम्यक् तत्र वयम् इदानीं व्याख्यातारम् अनुसरन्तः अग्रे गच्छामः। व्याख्याता कथयति ह्वयति ह्वयते कथयति इति कथयति शपि अयादेशः। सम्यक् मूले रूपद्वयं दत्तमस्ति खलु। कथयति आम् तर्हि लटि परस्मैपदपक्षे वदामः ह्वयति ह्वयतः ह्वयन्ति ह्वयसि ह्वयथः ह्वयथ ह्वयामि ह्वयावः ह्वयामः। आत्मनेपदपक्षे ह्वयते ह्वयेते ह्वयन्ते ह्वयसे ह्वयेथे ह्वयध्वे ह्वये ह्वयावहे ह्वयामहे। अत्र आङ् उपसर्गं योजयामः यदि आह्वयति आह्वयतः आह्वयन्ति इति परस्मैपदपक्षे, आत्मनेपदपक्षे आह्वयते आह्वयेते आह्वयन्तेति आत्मनेपदपक्षे रूपाणि सम्भवन्ति। अर्थभेदस्तु भवति, तद् स्पर्धायामाः इति आत्मनेपदप्रकरणे अर्थभेदविषये पठिष्यते। अग्रे व्याख्याता कथयति णलादौ अकिति लिट्यभ्यासस्योभयेषामिति अभ्यासस्यैव सम्प्रसारणे प्राप्ते सूत्रम् उच्यते। कथम्? अभ्यस्तस्य च इत्यस्ति। किमर्थः सूत्रारम्भः इति अपि स्पष्टतया बुद्धौ स्थापनीयं। तदर्थम् अवतरणिकाया व्याख्यातृभिः उच्यते, सा अवधानेन पठनीया भवतु। अभ्यस्तस्य इति तत्र प्रथमपुरुषस्य क्षन्तव्यः षष्ठीविभक्तेः एकवचनान्तं पदं भवति। च इति तु अव्ययपदं भवति। सम्यक् कथयति व्याख्याता ह्वस्सम्प्रसारणम् इत्यनुवर्तते। ह्व इति कृतात्वस्य ह्वे इत्यस्य षष्ठ्यन्तं नाम तस्मिन् ह्वस्सम्प्रसारणम् इत्यत्र कथयति तथा च अभ्यस्तीभूतस्य ह्वेयः सम्प्रसारणमिति लभ्यते। तथा सति णलि ह्वे अ इति स्थिते द्वित्वे ह्वे ह्वे अ इति जायते खलु। द्वित्वे कृते उभे अभ्यस्तम् इति अभ्यस्तसंज्ञायाम्
उत्तरखण्डस्य सम्प्रसारणे कृते पूर्वखण्डस्य अभ्यासस्य न सम्प्रसारणमिति निषेधः स्यात् इत्यतः आह अभ्यस्तीभविष्यतः इति सूत्रार्थः अवलोक्यताम्। अभ्यस्तीभविष्यतः ह्वेयः सम्प्रसारणं स्यात्। कथयति अग्रे, ननु यदि अभ्यस्तीभविष्यतः ह्वेयः सम्प्रसारणं तर्हि द्वित्वं बाधित्वा परत्वात् सम्प्रसारणे सति विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति न्यायात् द्वित्वं न स्यादित्यतः ततो द्वित्वं कथयति सम्प्रसारणानन्तरं द्वित्वमित्यर्थः। कुतः? पुनः प्रसङ्गविज्ञानात् सिद्धम् इति भावः। एषा च परिभाषा अस्माभिः पूर्वं पठितैव अस्ति। एवं खलु कथयति। तथा च णलि आत्वे कृते सम्प्रसारणे पररूपे हु इत्यस्य अणिपरतः आत्वं खलु क्रियते। किं जायते? रूपं किं साधनीयमस्ति? जुहाव इति। एवं खलु। णलि आत्वे कृते सम्प्रसारणे हु इत्यस्य द्वित्वे हुः कुहोश्चु इति च्युत्वे झुः तस्य जष्ट्वे अभ्यासचर्चा जुः अचुङ्यणिति जुहौ वृद्धौ न इति वृद्धौ आवादेशे जुहाव परिनिष्ठितं रूपमाह जुहाव इति मूले जुहाव। सम्यक् इति विशेषः। जुहवतुः द्विवचनस्य रूपमुक्तं खलु। जुहवतुः तत्र कथयति व्याख्याता अतुसि आत्वे आल्लोपं बाधित्वा अन्तरङ्गत्वात् अभ्यस्तस्य चैत्यनेन सम्प्रसारणे वारणादाङ्गं बलीयः इत्यस्य अनिश्चितया अन्तरङ्गत्वात् पूर्वरूपे कृते द्वित्वे ऊङ् इति भावः। सम्यक्। यद्यपि वचिष्वपि यजादिनां किति इति सम्प्रसारणेऽपि सिद्धमिदं तथापि अकिति आवश्यकम् अभ्यस्तस्य च इत्येतद् न्याय्यत्वात् इहापि भवति इति बोध्यं। सम्यक्। एवं जुहुः मूले दत्तं खलु। जुहुः कथयति भारद्वाजनियमात् थलिवेट् तदाह जुहोथ जुहविथ विकल्पेन इडागमः। यस्मिन् पक्षे इडागमः भवति तस्मिन् पक्षे जुहोथ, यस्मिन् पक्षे भवति तस्मिन् पक्षे जुहविथ इति भावः। द्विवचने बहुवचने अपि व्याख्याता कथयति मध्यमपुरुषे जुहुवथुः जुहुव, उत्तमपुरुषे च कथयति जुहाव जुहव अर्थात् ऋणमुत्तमो वा। जुहुविव जुहुविम प्रादिनियमादिट् अग्रे कथयति आत्मनेपदपक्षीयाणि रूपाणि कथयति अग्रे। जुहुवे जुहुवाते मूले एकं रूपं दत्तमस्ति जुहुवे। जुहुवे जुहुवाते जुहुविरे जुहुविषे जुहुवाथे जुहुविद्वे जुहुवे जुहुविवहे जुहुविमहे। सम्यक्। अग्रे अस्ति ह्वाता ह्वाता इति कथितासि आत्वं। सम्यक्। अतः परस्मैपदपक्षे ह्वाता ह्वातारौ ह्वातारः ह्वातासि ह्वातास्थः ह्वातास्थः ह्वातास्थ ह्वातास्मि ह्वातास्वः ह्वातास्मः। आत्मनेपदपक्षे ह्वाता ह्वातारौ ह्वातारः ह्वातासे ह्वातासाथे ह्वाताब्धे ह्वाताहे ह्वातास्वहे ह्वातास्महे। सम्यक्। अग्रे लृटः परस्मैपदपक्षे कथयति व्याख्याता ह्वास्यति ह्वास्यतः ह्वास्यन्ति ह्वास्यसि ह्वास्यथः ह्वास्यथ ह्वास्यामि ह्वास्यावः ह्वास्यामः। आत्मनेपदपक्षे ह्वास्यसे ह्वास्यते ह्वास्येते ह्वास्यन्ते ह्वास्यसे ह्वास्येथे ह्वास्यध्वे ह्वास्ये ह्वास्यावहे ह्वास्यामहे। ततः लोट् लकारः भवति अग्रे। तस्य परस्मैपदपक्षे ह्वयतु ह्वयतु ह्वयतात् ह्वयतां ह्वयन्तु ह्वय ह्वयतात् ह्वयतं ह्वयत ह्वयानि ह्वयाव ह्वयाम। आत्मनेपदपक्षे ह्वयता ह्वयतां ह्वयेतां ह्वयन्तां ह्वयस्व ह्वयेथां ह्वयध्वं ह्वयेव ह्वयै ह्वयावहै ह्वयामहै। सम्यक्। ततः लङि परस्मैपदपक्षे अह्वयत् अह्वयताम् अह्वयन् अह्वयः अह्वयतम् अह्वयत अह्वयम् अह्वयाव अह्वयाम। आत्मनेपदपक्षे अह्वयता अह्वयेताम् अह्वयन्त अह्वयथाः अह्वयेथाम् अह्वयध्वम् अह्वये अह्वयावहे अह्वये अह्वयावहि अह्वयामहि। विधिलिङ्गि कथयति
ह्वयेत् ह्वयेतां वृद्धिलङि परस्मैपदपक्षे कथयति। लङि आत्मनेपदपक्षे तु उक्तानि खलु, तानि उक्तानि। इदानीं लिङि परस्मैपदपक्षे कथयामः। ह्वयेत् ह्वयेतां ह्वेयुः, ह्वयेः ह्वयेतं ह्वयेत, ह्वयेयं ह्वयेव ह्वयेम। आत्मनेपदपक्षे ह्वयेत ह्वयेयातां ह्वयेरन्, ह्वयेथाः ह्वयेयाथां ह्वयेध्वं, ह्वयेय ह्वयेवहि ह्वयेमहि। सम्यक्। ततः अग्रे आशीर्लिङ्लकारः भवति, तस्य मूले हूयात् इति रूपं दत्तमस्ति। व्याख्याता तत्र कथयति, आशीर्लिङि आत्वे यासुटि कित्वात् वचिसुपीयादिनाङ्गिति सम्प्रसारणे पूर्वरूपे अकृतसार्वधातुकयोर्दीर्घः इति दीर्घति भावः। सम्यक्। अतः हूयात् हूयास्तां हूयासुः हूयाः हूयास्तं हूयास्त हूयासं हूयास्व हूयास्म। आत्मनेपदपक्षे मूले दत्तमस्ति। ह्वासीष्ट कथयति, आशीर्लिङि स्यूटि रूपं। ह्वासीष्ट ह्वासीयास्ताम्, एवं खलु। ह्वासीरन् ह्वासीष्ठाः ह्वासीयास्थां ह्वासीध्वं ह्वासीय ह्वासीवहि ह्वासीमहि, एवं रूपाणि। लुङि विशेषमाः सूत्रमस्ति। लिपिसिचि मूले पश्यन्तु, लिपिसिचि ह्वश्च तार्तीकं सूत्रम्, अर्थात् तृतीयाध्यायस्थं सूत्रम्। तत्र कथयति, नाम पदच्छेदमादौ प्राप्नुमः। लिपिसिचि ह्वः पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति, च इति अव्ययपदं भवति। व्याख्याता कथयति, लिपि सिचि ह्वा एते येषां समाहारद्वन्द्वात् पञ्चमी विभक्तेः एकवचनं भवति। सम्यक्। च्लेः सिचित् इत्यतः च्लेः इति अस्तिवक्तिख्यातिभ्योम् इत्यतः अङ् च अनुवर्तते, तदा एभ्य इति मूले अवलोकनीयः सूत्रार्थः। एभ्यश्च्लेश्चङ् स्यात् इति। इदं परस्मैपदविषयम्। आत्मनेपदे विकल्पविधानात् तदाह आत्मनेपदेष्वन्यतरस्याम् इत्यस्ति। आत्मनेपदेषु इति सप्तम्यन्तम् अस्ति, अन्यतरस्याम् इति विकल्पद्योतकम् अव्ययं सप्तमी विभक्तिप्रतिरूपकं भवति। सम्यक्। कथयति, आतो लोपः नैव आत्मनेपदेष्वन्यतरस्याम् इत्यस्य तर्हि सूत्रस्य अर्थः कः अवगन्तव्यः इति चेत्, आत्मनेपदे लिप् सिच् अपि च ह्वा एतेभ्यः धातोः परतः विद्यमानस्य च्लेः स्थाने विकल्पेन अङ् प्रत्ययः भवति इति भावः। परस्मैपदे तु नित्यतैव अङ् इति। सम्यक्। अतः तत्र कथयति, अफ्वा अत् इति स्थिते आतोलोप इति च इति आल्लोपः इत्यर्थः। अफ्वत् इति नाम आतोलोपः इति सूत्रं स्मारितं खलु। अफ्वत् अफ्वताम् अफ्वन् कथयति, अफ्वताम् अफ्वन् इति इत्यादीनि रूपाणि भवन्ति। तर्हि कथम्, अफ्वत् अफ्वताम् अह्वन् अह्वः अह्वतम् अह्वत अह्वम् अह्वाप अह्वाम इति तत्र परस्मैपदपक्षे रूपाणि इमानि भवन्ति। अत्र आङ् उपसर्गं योजयामः चेत् आह्वत् आह्वताम् आह्वन् आह्वः आह्वतम् आह्वत आह्वम् आह्वाव आह्वाम, एवं रीत्या रूपाणि भवितुम् अर्हन्ति। आत्मनेपदपक्षे तु अह्वत इति कथयति। व्याख्याता कथयति, अह्वत कथयति, अह्वत कथयति, लुङि आत्मनेपदे अङिरूपम् अङि रूपमिदं भवति। अग्रे कथयति, अह्वेताम् अह्वन्त इत्यादि। अह्वत अह्वेताम् अह्वन्त अह्वताः अह्वेताम् अह्वध्वम् अह्वे अह्वावहि अह्वामहि इति इमानि रूपाणि भवन्ति। कथयति, अङभावपक्षे आह अह्वास्त, मूले पश्यन्तु, अह्वास्त। सम्यक्। अतः अत्र अह्वास्त अह्वासाताम् अह्वासत। व्याख्याता कथयति, अह्वासत इत्यादि। मध्यमपुरुषे अह्वास्थाः अह्वासाथाम् अह्वाध्वम् अह्वासि अह्वास्वहि अह्वास्महि, एवं रूपाणि
अङ्भावपक्षे भवन्ति। लृङि कथयति किं? परस्मैपदपक्षे अफास्यत, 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 अफास्यताम्, अफास्यन्, अफास्यः, अफास्यतम्, अफास्यत, अफास्यम्, अफास्याव, अफास्याम। सम्यक्। आत्मनेपदपक्षे अफास्यत, अफास्येताम्, अफास्यन्त, अफास्यथाः, अफास्येथाम्, अफास्यध्वम्, अफास्ये, अफास्यावहि, अफास्यामहि। सम्यक्। एवं रूपाणि भवन्ति। ततः अग्रे धातुः वर्तते वद इति। वद व्यक्तायां वाचि इति अस्ति। नवोत्तरसहस्रतमः अयं धातुः भवति। आम् इति कथयति अच्छवदति कथयति, व्याख्याता कथयति अज्झलविभागेन स्पष्टोच्चारणे इत्यर्थः। अज्झलविभागेन स्पष्टोच्चारणे इत्यर्थः। कस्य? व्यक्तायां वाचि इत्यस्य अर्थः नाम स्पष्ट व्यक्तावाक् नाम अज्झल नाम हलां व्यञ्जनानां स्वराणां च यत्र स्पष्टतया विभागपूर्वकतया स्पष्टतया उच्चारणं भवति, तादृशे अर्थे अयं धातुः प्रयुज्यते इति भावः। सेड् अयं नाम सेड् वर्तते, इट् सहितः वर्तते। सम्यक्। ततः कथयति वद व्यक्ता, अग्रे कथयति अच्छ वदति इति कथयति। अच्छ इति अव्ययम् आभिमुख्ये, अभिमुखं वदति इत्यर्थः। अच्छगत्यर्थवदेषु इति गतित्वात् अच्छ इत्यस्य धातोः प्रागेव प्रयोगः इति भावः। नाम गतिसंज्ञा वर्तते। असंहिततया अपि वक्तुं लेखितुं शक्यमिदम् अच्छ वदति। एवं खलु। अतः परस्मैपदी एव एषः धातुः इति कृत्वा वदति, वदतः, वदन्ति, वदसि, वदथः, वदथ, वदामि, वदावः, वदामः इति इमानि रूपाणि अत्र भवन्ति। सम्यक्। ततः लटि कश्चन विशेषः कथयति व्याख्याता अकिति लिटि द्वित्वे लिट्यभ्यासस्योभयेषामिति सम्प्रसारणम् इति मत्वा आह किमाह उवाद इति कथयति। किति लिटि तु वचिसुपीयजादीनां किति इति द्वित्वात् प्राक्सम्प्रसारणे कृते द्वित्वे सवर्णदीर्घ इति मत्वा आह ऊदतु। उवाद ऊदतुः ऊदुः इति बहुवचने अपि रूपमत्र अवगन्तव्यं खलु। मानव। ततः मध्यमपुरुषस्य एकवचने उवदिथ इति कथयति। व्याख्याता कथयति द्वित्वे अभ्यासस्य सम्प्रसारणम् इति भावः। ऊदथुः ऊद इति मध्यमपुरुषः। उत्तमपुरुषः उवाद उवद ऊदिव ऊदिमा नाम उवाद उवद अणलुत्तमो वा ऊदिव ऊदिमा ऊदिव ऊदिमा इति। अग्रे लुट्लकारः वदिता इति रूपं मूले तासि इट् इति कथयति व्याख्याता। वदिता वदितारो वदितारः वदितासि वदितास्थः वदितास्थ वदितास्मि वदितास्मः वदितास्मः वदितास्वः वदितास्मः। लृटि कथयति व्याख्याता वदिष्यति वदिष्यतः वदिष्यन्ति वदिष्यसि वदिष्यथः वदिष्यथ वदिष्यामि वदिष्यावः वदिष्यामः। लोटि कथयति वदतु वदतात् वदतां वदन्तु वद वदतात् वदतं वदत वदानि वदाव वदामः। लङि कथयति अवदत् अवदताम् अवदन् अवदः अवदतम् अवदत अवदम् अवदाव अवदाम। लिङि कथयति वदेत् वदेतां वदेयुः वदेह वदेतं वदेत वदेयं वदेव वदेम। ततः आशीर्लिङि कथयति उद्यात् इति कथयति। आशीर्लिङि यासुडः कित्वात् वचिसुपीयजादिनाङ्गिति सम्प्रसारणम् इति भावः। उद्यात् उद्यास्ताम् उद्यासु उद्याः उद्यास्तम् उद्यास्त उद्यासम् उद्यास्व उद्यास्म। सम्यक्। ततः कथयति अवादीत् नैव अवादीत् इत्यत्र हलन्तलक्षणवृद्धेः नेट् इति निषेधेऽपि अतो हलादेर्लघु इति वृद्धिविकल्पमाशङ्क्य वदधातोः पृथग्ग्रहणात् वृद्धिः इति अभिप्रेत्य आह वदव्रजेति। वदव्रज हलन्तस्याचः इति वृद्धिः अवादीत्। एवं खलु। कथयति एतदर्थमेव
वदव्रजहलन्तस्याचः इत्यत्र वदधातोः पृथग्ग्रहणमिति भावः। सम्यक्। अथ अवादीत् इत्येव, अवदीत् इति तु न। एवं खलु। अवादीत् अवादिष्टाम् अवादिषुः अवादिः अवादिष्टम् अवादिष्ट अवादिशम् अवादिष्व अवादिष्म। सम्यक्। अतः विकल्पवृद्धिः तु असाधु एव, नित्यवृद्धिरेव इति भावः। सम्यक्। ततः लृङ्लकारः भवति खलु। अवदिश्यत् अवदिश्यताम् अवदिश्यन् अवदिश्यः अवदिश्यतम् अवदिश्यत अवदिश्यम् अवदिश्याव अवदिश्याम इति एवम् अत्र रूपाणि भवन्ति। वदधातोः इमानि रूपाणि भवन्ति। सम्यक्। ततः अग्रे कथयति टु ओष्वि इति मूले टु ओष्वि गतिवृद्ध्योः इत्युच्यते खलु। कथयति टुकारोकारश्चेत् टुकारः उकारः च इत् नाम इत् संज्ञकः भवति इति भावः। सम्यक्। अतः श्वयति इति अस्ति अग्रे। कथयति शपि गुणायादेशौ श्वयति श्वयतः श्वयन्ति श्वयसि श्वयथः श्वयथ श्वयामि श्वयावः श्वयामः। सम्यक्। कथयति लिटि तु अकिति णलादौ लिट्यभ्यासस्योभयेषामिति अभ्यासस्य नित्यं सम्प्रसारणे प्राप्ते किति तु अतुसादौ द्वित्वाद्वराग् वचिसुबीजजादिनां किति नित्यं सम्प्रसारणे प्राप्ते आह नाम विकल्पेन सम्प्रसारणम् इष्टमिति कृत्वा सम्प्रसारणविकल्पविधायकं सूत्रमग्रे उच्यते। विभाषा श्वेः इत्यस्ति। विभाषा इति प्रथमान्तं वर्तते, श्वेः इति षष्ठ्यन्तं वर्तते। श्रेयस् सम्प्रसारणं व्याख्याता कथयति सम्प्रसारणमिति श्रेयस् सम्प्रसारणम् इत्यतस्तदनुवृत्तेः इति भावः। मूले सूत्रार्थः अवलोक्यताम्। श्वयते सम्प्रसारणं वा स्यात् लिटि यङि च इत्युच्यते। कथयति लिटि यङि च कथयति लिड्यङोः इत्यनुवृत्तेरिति भावः। लिड्यङोश्च इति अस्ति खलु। अतः ततः तद् अनुवर्तते इति। अस्तु। शुशाव शुशवतुः कथयति णलि अभ्याससम्प्रसारणं बाधित्वा द्वित्वात् प्रागेव परत्वात् अनेन सम्प्रसारणे कृते ततो द्वित्वे वृद्ध्यावादेशौ इति भावः। शुशाव अकित्वात् वचिसुबीजादिनाङ् इत्यत्र नात्र प्राप्तिः इत्यस्य नात्र प्राप्तिः कथयति। तथा च लिटि अकित्सु एकवचनेषु द्वित्वात् प्राग् अप्राप्तस्य सम्प्रसारणस्य विकल्पविधिः। कथयति शुशुवतुः इत्यादि द्विवचन बहुवचनेषु तु द्वित्वात् प्राग् वचिसुबीजादिनाङ् इति प्राप्तस्य सम्प्रसारणस्य विकल्पविधिः। तथा च उभयत्र विभाषेयम्। एषा उभयत्र विभाषा भवति। सम्यक् इति। तर्हि तत्र नाम इदं सम्प्रसारणपक्षीयं रूपं खलु। शुशाव शुशुवतुः शुशुवुः वा न वा। ततः शुशुविथ शुशुवतुः शुशुव शुशव शुशाव अणुलुत्तमो वा शुशुविव शुशुविम एवं रूपाणि। सम्यक्। अग्रे कथयति यंशे तु अप्राप्तविभाषैवेयम् शोषूयते शेष्वीयते तद् ञङन्तप्रकरणे अग्रे इतोपि विस्तरेण पठिष्यते। कथयति तत्र णलि एतत् सम्प्रसारणाभावपक्षे श्वि इत्यस्य द्वित्वानन्तरम् अभ्याससम्प्रसारणे शुश्वाय इति प्राप्ते आह किमाह नाम एतत् सम्प्रसारणाभावपक्षे इदानीं चिन्तनं क्रियते। किं कथयति श्वयतेर्लिट्यभ्यासलक्षणप्रतिषेधः इति वार्तिकमस्ति। श्वयतेर्लिट्यभ्यासलक्षणप्रतिषेधः कथयति तेन लिट्यभ्यासस्योभयेषाम् इति सम्प्रसारणं न। कथयति लिटि अभ्याससम्प्रसारणस्य प्रतिषेधो वक्तव्यः इत्यर्थः। तथा च श्वी इति अभ्यासस्य सम्प्रसारणाभावात् अभ्यासे इकारः एव श्रूयते इत्याह तेनेति तेन लिट्यभ्यासस्य वेषाम् इति सम्प्रसारणं न। अतः शिश्वाय शिश्वीयतुः। सम्यक्। कथं रूपाणि शिश्वाय शिश्वीयतुः एवं खलु। शिश्वीयतुः शिश्वीयुः एवं खलु। शिश्वीयथ शिश्वीयथुः शिश्वीय
शिश्वाय शिश्वय शिश्वाय शिश्वीव शिश्वीम इति इमानि रूपाणि लिट् लकारे अत्र अवगन्तव्यानि। एवं खलु। शिश्वाय शिश्वीव शिश्वीम इति सम्यक्। अग्रे तत्र लकारः अयं लिट् सम्पन्नः खलु, मूले लुट् अग्रे दीयते श्वैता, अतः तस्य रूपाणि वदामः। श्वैता श्वैतारो श्वैतारः श्वैतासि श्वैतास्तः श्वैतास्थः श्वैतास्मि श्वैतास्वः श्वैतास्मः। परस्मैपदी एव अयं धातुः। सम्यक्। ततः लृट् लकारः भवति। तस्य रूपं तु व्याख्यायां मूले न दत्तम्, अस्माभिरेव वक्तव्यं, चिन्तनीयं। श्वयिष्यति। सम्यक्। श्वयिष्यति श्वयिष्यतः श्वयिष्यन्ति श्वयिष्यसि श्वयिष्यथः श्वयिष्यथ श्वयिष्यामि श्वयिष्यावः श्वयिष्यामः। लोटि। श्वयतु श्वयतात् श्वयतां श्वयन्तु श्वय श्वयतात् श्वयतं श्वयत श्वयानि श्वयाव श्वयाम। लङि। अश्वयत् अश्वयताम् अश्वयन् अश्वयः अश्वयतम् अश्वयत अश्वयम् अश्वयाव अश्वयाम इति लिङि। दत्तमस्ति रूपं मूले श्वयेत्। श्वयेत् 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 श्वयेतां श्वयेयुः श्वयेः श्वयेतं श्वयेत श्वयेयं श्वयेव श्वयेम। सम्यक्। आशीर्लिङ्गः रूपं दत्तमस्ति शूयात्। व्याख्याता कथयति आशीर्लिङ्गि यासुडः कित्वात् वचिसुपि यजादिनाङ्गिति सम्प्रसारणे पूर्वरूपे कृतसार्वधातुकयोर्दीर्घः इति दीर्घः इति बहवः। सम्यक्। शूयात् शूयास्तां शूयासुः शूयाः शूयास्तं शूयास्त शूयासं शूयास्व शूयास्म इति इमानि रूपाणि भवन्ति। अग्रे लुङि विशेषणाः। जृस्तम्भु। तत्र सूत्रं पठितं खलु पूर्वं। जृस्तम्भुं रुचुं रुचु ग्रुचु ग्लुचु ग्लुञ्चुषिभ्यश्च पूर्वं पठितमस्ति सूत्रं। सम्यक्। कथयति इति अङ् वा नाम विकल्पेन अङ् भवति कथयति। तथा च अश्वि अत् इति स्थिते इञि प्राप्ते सूत्रमारभ्यते किं श्वयतेरः इत्यस्ति। श्वयतेः इति षष्ठी विभक्तेः एकवचनम्, अह इति प्रथमान्तं। सम्यक्। कथयति श्वयतेः अह इति छेदः श्वयतेः इति श्तिपानिर्देशः श्विधातोरित्यर्थः अलोन्त्यस्य इति अन्त्यस्य इकारस्य लभ्यते ऋदृशोङिगुणः इत्यतः अङीत्यनुवर्तते तदाह श्वयतेः इकारस्य सूत्रार्थः मूले द्रष्टव्यः। श्वयतेः इकारस्य आकारः स्यात् अङि खलु। कथयति अश्व अत् इति स्थिते सवर्णदीर्घाशङ्क्याः पररूपम् आर्धधातुकोपदेशे अदन्तत्वाभावान् आल्लोपः। एवं खलु। पररूपं भवति केन अतोगुणेन। अतः किं रूपं भवति अश्वत् अश्वताम् अश्वन् कथयति अश्वन् इति कथयति। इति प्रथमपुरुषस्य मूले रूपाणि उक्तानि सन्ति। अग्रे व्याख्याता कथयन् अस्ति अश्वः अश्वतम् अश्वत अश्वम् अश्वाव अश्वाम इति अङ्पक्षे रूपाणि। सम्यक्। कथयति अङ्भावपक्षे त्वाः विभाषा धेट्स्योः सूत्रं पूर्वं पठितमस्ति। इति चङ् कथयति विभाषेति एतेन चिलेः चङ् भवति। कथयति इयङ् इति कथयति इयङ् मूले उक्तं खलु इयङ् कथयति चङि इति द्वित्वम् इत्यपि ज्ञेयं। तदाह अशिश्वयत् इति चङि इत्यनेन द्वित्वमपि भवति। अतः अशिश्वयत् कथयति अङश्च अभावे तु अश्वि इति स्थिते इकारस्य विरुद्धौ सत्याम् आयादेशे अश्वायीति प्राप्ते आह हम्यन्त इति अग्रिमः विषयः। आदौ अशिश्वयत् इति एवं रीत्या यानि रूपाणि सिद्धानि तानि रूपाणि सकृत वदामः। अशिश्वयत् अशिश्वयताम् अशिश्वयन् अशिश्वयः अशिश्वयतम् अशिश्वयतम् अशिश्वयत अशिश्वयम् अशिश्वयाव अशिश्वयाम इत्येवं रूपाणि। सम्यक्। अग्रे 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 किम् अश्वयीत् इति दृश्यते खलु मूले इतोपि तत्र व्याख्याता कथयति चङि इति द्वित्वपि ज्ञातमस्तु। ततः अग्रे अङश्चङश्चाभावे इत्यतः पुनः अवलोक्यतां व्याख्या। अङश्चङश्चाभावे तु अश्वि ईत् इति स्थिते
इकारस्य सिजिवृद्धौ सत्याम् आयादेशे अश्वायीत् इति प्राप्ते आह हन्यन्तक्षणश्वस इति पूर्वं सूत्रम् अस्माभिः पठितं खलु। हन्यन्तक्षणश्वसजागरणी श्व्येति ताम् इति न वृद्धिः कथयति। श्वीग्रहणादिति भावः न च नेट् इत्येव सिजिवृद्धेः निषेधसिद्धेः पृथक् श्वीग्रहणं व्यर्थमिति वाच्यं। नेट् इति निषेधस्य हलन्तलक्षणवृद्धिमात्रविषयत्वात् न च अश्वी इति स्थिते सिचिवृद्ध्यपेक्षया परत्वादन्तरङ्गत्वाच्च इकारस्य गुणे एकारे कृते इगन्तत्वाभावेन सिचि वृद्ध्यप्राप्त्या अयादेशे कृते यान्तत्वेन हलन्तलक्षणवृद्धेर्निषेधसिद्धेः हम्यन्तक्षण इत्यतः श्वीग्रहणं व्यर्थमिति वाच्यम्। अनवकाशतया अपवादत्वेन गुणं बाधित्वा सिचिवृद्धेः प्राप्तौ तन्निषेधार्थमित्यलम्। सम्यक् अस्तु। तर्हि अस्मिन् पक्षे अपि रूपाणि वदामः। किम् अश्वयीत् इत्यस्ति खलु। अश्वयीत् अश्वयिष्टाम् अश्वयिषुः अश्वयीः अश्वयिष्टम् अश्वयिष्ट अश्वयिषम् अश्वयिष्व अश्वयिष्म। सम्यक् इति लुङि एतावान् विशेषः अत्र वर्तते। सम्यक्। तर्हि लृङि कथं रूपम्? अश्वयिष्यत् अश्वयिष्यताम् अश्वयिष्यन् अश्वयिष्यः अश्वयिष्यतम् अश्वयिष्यत अश्वयिष्यम् अश्वयिष्याव अश्वयिष्याम इति इमानि रूपाणि अत्र भवन्ति। सम्यक्। वृत् इति कथयति, व्याख्याता कथयति, वृदित्यस्य व्याख्यानं यजादयो वृत्ताः। यजादयः सम्पन्नाः इति भावः। सम्यक्। अग्रे केचन विशेषाः इतोपि उच्यमानाः सन्ति। अत्र ननु इत्यतः पठनीयं। किं कथयति? ननु भ्वादयः वृत्ताः इति कुतः न व्याख्यायते इत्यतः आह भ्वादिस्त्वाकृतिगणः इति मूले पश्यन्तु। नाम एवं जातीयकाः अन्येपि धातवः अत्र अन्तर्भाव्यन्ते इति भावः। सम्यक्। तेन चुलुम्पति इत्यादिसङ्ग्रहः चुलुम्पधातुर्लोपार्थकः तस्यापि भ्वादिगणे पाठात् षड्विकरणत्वम् इति भावः इति भ्वादयः। अन्ते आगत्य कथयति इति नाम भ्वादिगणस्थाः धातवः सम्पन्नाः इत्यस्ति खलु। तस्य च तदेव चुलुम्पति चुलुम्पतः चुलुम्पन्ति चुलुम्पसि चुलुम्पतः चुलुम्पतः चुलुम्पामि चुलुम्पाव चुलुम्पामः इत्यादीनि रूपाणि भविष्यन्ति। कथयति न चैवं सति अदभक्षणे इत्यादीनां वक्ष्यमाणानां धातुत्वं कथमिति शङ्क्यम्। षड्विकरणाः भ्वादयः समाप्ताः इत्यर्थात्। एवं खलु। षड्विकरणाः भ्वादयः समाप्ताः, अन्ये तु इतोपि अग्रे वक्ष्यन्ते इति भावः। सम्यक्। अग्रे सूत्रमत्र पठ्यते। ऋतेरीयङ् इत्यस्ति। तत्र ऋतेः इति पञ्चम्यन्तं पञ्चमीविभक्तेः एकवचनान्तं भवति। ईयङ् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र कथयति व्याख्याता ऋतेः धातुपाठे अदर्शनादाः ऋतिः सौत्रः इति। ऋतिः सौत्रः नाम सौत्रः धातुः भवति। सौत्रः तस्मात् इयङ् स्यात् स्वार्थे, नाम इयङ् इति प्रत्ययः स्वार्थे भवति इति भावः। कथयति अर्थविशेषस्य अनिर्देशादिति भावः। तकारान्तः धातुः अयम् इकारनिर्दिष्टः न तु इकारान्तः। इदन्तत्वे हि सवर्णदीर्घेण एव सिद्धे इयङ् इति ईकारोच्चारणवैयर्थ्यात्। सम्यक्। ततः कथयति न च इदन्तत्वे सति एरनेकाच संयोगपूर्वस्य येण स्यादिति वाच्यम्। एवमपि ऋतेर्ञः इति ञप्रत्यये कृते अकृतसार्वधातुकयोर्दीर्घः इति दीर्घेणैव सिद्धे इयङ् विधिवैयर्थ्यात् एके इति। ततः पूर्वं मूले उक्तं किं जुगुप्सायाम् अयं धातुः इति बहवः नाम केचन जनाः कथयन्ति।
कृपायां चेत्येके नाम कृपायाम् अयं ऋतधातुः वर्तते एके कथयन्ति अन्ये इत्यर्थः ऋधीयते इति अस्ति तत्र लटि खलु रूपाणि यतोहि इयं भवति ङित्वात् पुनः तत्र अनुदात्तङ्गितात्मनेपदमित्यनेन आत्मनेपदम् उत्पद्यते इति भावः अतः ऋधीयते ऋधीयेते ऋधीयन्ते ऋधीयसे ऋधीयेथे ऋधीयध्वे ऋधीये ऋधीयावहे ऋधीयामहे इति रूपाणि भवन्ति कथयति इयङः अदन्तत्वात् शपि पररूपं सम्यक् अग्रे कथयति ऋधीयाञ्चक्र इत्यादि कथयति कास् प्रत्ययादामन्त्रे ऋटि इत्यां सम्यक् अतः ऋतीयाञ्चक्रे ऋतीयाञ्चक्राते ऋतीयाञ्चक्रिरे ऋतीयाञ्चक्रुषे ऋतीयाञ्चक्राथे ऋतीयाञ्चक्रुद्भे चक्रुड्भे ऋतीयाञ्चक्रे ऋतीयाञ्चक्रुवहे ऋतीयाञ्चक्रिमहे भुवः अनुप्रयोगे ऋतीयां बभूव ऋतीयां बभूवतुः ऋतीयां बभूवुः ऋतीयां बभूविथ ऋतीयां बभूवथुः ऋतीयां बभूव ऋतीयां बभूव ऋतीयां बभूविव ऋतीयां बभूविम असः अनुप्रयोगे ऋतीयामास ऋतीयामासतुः ऋतीयामासुः ऋतीयामास ऋतीयामासथुः ऋतीयामास ऋतीयामास ऋतीयामासिव ऋतीयामासिम इति इमानि रूपाणि भवन्ति इति लिटि रूपाणि भवन्ति असः अनुप्रयोगे अपि सम्यक् अग्रे व्याख्याता कथयति ऋतीयता नाम लुटिरूपं ऋतीयता ऋतीयातारौ ऋतीयता ऋतीयतारौ ऋतीयतारः ऋतीयतासे ऋतीयतासाथे ऋतीयताद्भे ऋतीयताहे ऋतीयतास्वहे ऋतीयतास्महे सम्यक् अग्रे लृटः रूपं कथयति ऋतीयिष्यते ऋतीयिष्येते ऋतीयिष्यन्ते ऋतीयिष्यसे ऋतीयिष्येथे ऋतीयिष्यद्भे ऋतीयिष्ये ऋतीयिष्यावहे ऋतीयिष्यामहे लोटः रूपं ददाति ऋतीयतां ऋतीयतां ऋतीयेतां ऋतीयन्तां ऋतीयस्व ऋतीयेथां ऋतीयध्वं ऋतीये ऋतीयावहि ऋतीयामहि तत्र अजादिः धातुः अतः आडजादीनाम् आटश्च इति स्मर्तव्यं तत्र लङः रूपं ददाति आर्तीयता आर्तीयेताम् आर्तीयन्त आर्तीयथाः आर्तीयेथाम् आर्तीयध्वम् आर्तीये आर्तीयावहि आर्तीयामहि ततः विधिलिङ्गः रूपं ददाति ऋतीयेता ऋतीयेयातां ऋतीयेरन् ऋतीयेथाः ऋतीयेयाथां ऋतीयेध्वं ऋतीयेया ऋतीयेवहि ऋतीयेमहि आशीलिङ्गि कथयति ऋतीयीशीष्ट ऋतीयीशीयास्तां ऋतीयीशीरन् ऋतीयीशीष्ठाः ऋतीयीशीयास्थां ऋतीयीशीध्वं ऋतीयीशीय ऋतीयीशीवहि ऋतीयीशीमहि नुः रूपं ददाति आर्तीयीशिष्ट अत्रापि आडजादीनाम् आटश्च आर्तीयिष्ट आर्तीयीषाताम् आर्तीयिषत आर्तीयिष्ठाः आर्तीयिषाथाम् आर्तीयिध्वम् आर्तीयिषि आर्तीयिष्वहि आर्तीयिष्महि लृङः रूपं ददाति आर्तीयिष्यत आर्तीयिष्येताम् आर्तीयिष्यन्त आर्तीयिष्यत आर्तीयिष्यथाः आर्तीयिष्येथाम् आर्तीयिष्यध्वम् आर्तीयिष्ये आर्तीयिष्यावहि आर्तीयिष्यामहि अग्रे कथयति आनर्तेति मूले किमुक्तम् आर्धधातुकविवक्षायां तु आयादय आर्धधातुके वा इति इयङभावे शेषात् कर्तरि परस्मैपदम् खलु इति उच्यते नाम परस्मैपदपक्षे अपि रूपाणि अत्र भवन्ति इति भागः नाम आयादयार्धधातुके वा इति विकल्पः पूर्वं पठितः खलु नाम आर्धधातुकलकारेषु एते आयादयः विकल्पेन भवन्ति सम्यक् तेषु एव अयम् इयम् अपि अस्ति खलु आयादिषु अतः आर्धधातुलकारः प्रथमतया कः भवति अयं भवति खलु कः लिट् तत्र कथयति आनर्त कथयति ऋत् इति तकारान्तात् लिटि णलि द्वित्वे उरदत्वे
रप्रत्यहरादिशेषे अत आदेः इति अभ्यासस्य दीर्घे तस्मान् नुडुविहल इति नुडुविधौ ऋकारैकदेशो रेफो हल्त्वेन गृह्यते इत्युक्तेरिति भावः। आनर्ता द्विवचने कथयति आनृततुः आनृतुः अनिट्सु अस्य अपाठात् थलिनित्यमिट् आनर्तिथ आनृतथुः आनृता उत्तमपुरुषस्य रूपाणि कथयति आनर्त आनर्तिव आनर्तिम लुटपि आर्धधातुकलकारः भवति अतः तस्य रूपं व्याख्याता कथयति अर्तिता अर्तितारौ अर्तितारः अर्तितासि अर्तितास्थः अर्तितास्थ अर्तितास्मि अर्तितास्वः अर्तितास्मः लिटि कथयति मूलेऽपि दत्तमस्ति अर्तिष्यति व्याख्यात्रापि दत्तमस्ति अर्तिष्यति अर्तिष्यतः अर्तिष्यन्ति अर्तिष्यसि अर्तिष्यथः अर्तिष्यथ अर्तिष्यामि अर्तिष्यावः अर्तिष्यामः आशीलिङ्गे कथयति ऋत्यात् ऋत्यात् ऋत्यास्तां ऋत्यासुः ऋत्याः ऋत्यास्तं ऋत्यास्त ऋत्यासं ऋत्यास्व ऋत्यास्म ततः आर्तीदिति लुमः कथयति मूलरूपं व्याख्याता तत्र कथयति आर्तीदिति ईटिति सिजलोपे आडागमः आर्तीत् आर्तिष्ठाम् आर्तिषुः आर्तिः आर्तिष्ठम् आर्तिष्ठ आर्तिषम् आर्तिष्व आर्तिष्म लृङि कथयति आर्तिष्यत् आर्तिष्यताम् आर्तिष्यन् आर्तिष्यः आर्तिष्यतम् आर्तिष्यत आर्तिष्यम् आर्तिष्याव आर्तिष्यामः सम्यक् यतोहि लृङपि आर्धधातुकलकार एव किल इति आर्धधातुकपक्षेऽपि विशेषः उक्तः भवन्तः तत्त्वबोधिनीं पश्यन्ति चेत् पश्यन्तु ऋतेरियङ् इति सूत्रम् अदादिगणव्याख्यातं वर्तते तेन परन्तु बालमनोरमाकारमतानुसारेण तु भुवादिप्रकरणे एव इदं सूत्रं व्याख्यातं दृश्यते अत्र मतभेदः अस्ति कैश्चित् इदं सूत्रं भुवादिप्रकरणे व्याख्यायते कैश्चित् अदादिप्रकरणे अपि व्याख्यायते इति मूले कथयति इति तिङन्ते भुवादिप्रकरणम् इति व्याख्याता कथयति इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमाख्यायां षड्विकरणनिरूपणं समाप्तम् इति भुवादिप्रकरणम् अत्र परिसम्पन्नं भवति मित्राणि महता श्रमेण अपि च दीर्घम् इदं प्रकरणं दीर्घेण प्रकरणेन अस्माभिः 10,000 धातवः पठिताः तत्र चुलुम्प इत्यपि स्वीकुर्मः ऋत् इति सौत्रमपि स्वीकुर्मः तर्हि तु 12,000 धातवः अत्र भवन्ति समग्रेपि धातुपाठे आहत्य उपद्विसहस्रं धातवः वर्तन्ते तत्र अर्धभागस्तु भुवादिगणः एव भवति षड्विकरणः अत्र भवति क्वचित् अपवादाः अपि दृष्टाः अथवा विकल्पेन यथा श्नुः श्यन् इति विकल्पेन अस्माभिः दृष्टं मध्ये मध्ये अत्र बहवः आधारभूताः विषयाः पठिताः ये अग्रिमगणेषु अपि अन्तर्भविष्यन्ति अतः तान् वयं बुद्धौ स्थापयितुं यत्नं कुर्मः अथवा अपेक्षानुसारम् अग्रे तु स्मरिष्यामः एव अग्रिमे पाठे वयम् अदादिप्रकरणमादाय पुनः उपस्थिताः भविष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति च निर्गुणैर्महर्षिभिर्हृदिवं तोष्टुय्यमानोऽप्यगुणो विभिर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च भुवादिप्रकरणस्यास्य अन्तिमः एषः पाठः 47-तमः पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः।